अथ श्री आदित्यकवचम्। ओम अस्य श्रीमद् आदित्यकवचस्तोत्रमहामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगति छन्दसि गृणीरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्रीसूर्यनारायणप्रीत्यर्थे जपे विनियोगः। उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरैस्तदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन्नाम यस्तुर्यकवचं सदा। गृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्तौष्वौ नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गलं पातु त्विषाम्पतिः पादौ बृध्नस्तदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकस्वामिन् नारायण जगत्पते अयातयामतं कञ्चिद्वेदरूपं प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामाविवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्ना सूर्यलोकमवाप्नुयात्। जय जय श्री स्कन्दपुराणे गौरीखण्डे आदित्यकवचम्। ओम तत्सत् श्री सूर्यार्पणमस्तु। अथ श्री आदित्यकवचम्। ओम अस्य श्रीमद् आदित्यकवचस्तोत्रमहामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगति छन्दसि गृणीरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्रीसूर्यनारायणप्रीत्यर्थे जपे विनियोगः। उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरैस्तदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन्नाम यस्तुर्यकवचं सदा। गृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्तौष्वौ नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गलं पातु त्विषाम्पतिः पादौ बृध्नस्तदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकस्वामिन् नारायण जगत्पते अयातयामतं कञ्चिद्वेदरूपं प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा
दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामाविवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्ना सूर्यलोकमवाप्नुयात्। जय जय श्री स्कन्दपुराणे गौरीखण्डे आदित्यकवचम्। ॐ तत्सत् श्री सूर्यार्पणमस्तु। अथ श्री आदित्यकवचम्। ॐ अस्य श्रीमद् आदित्यकवचस्तोत्रमहामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगति छन्दसि गृणीरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्रीसूर्यनारायणप्रीत्यर्थे जपे विनियोगः उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरैर्सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन्नाम यस्तुर्यकवचं सदा गृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्तौष्वौ नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गलं पातु त्विषाम्पतिः पादौ बृध्नस्तदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकस्वामिन् नारायणजगत्पते अयातयामतं कञ्चिद्वेदरूपं प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामाविवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्ना सूर्यलोकमवाप्नुयात्। जय जय श्री स्कन्दपुराणे गौरीखण्डे आदित्यकवचम्। ॐ तत्सत् श्री सूर्यार्पणमस्तु। अथ श्री आदित्यकवचम्। ॐ अस्य श्रीमद् आदित्यकवचस्तोत्रमहामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगति छन्दसि गृणीरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्रीसूर्यनारायणप्रीत्यर्थे जपे विनियोगः उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरैर्सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन्नाम यस्तुर्यकवचं सदा गृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु
श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ गृहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्तौष्वौ नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गलं पातु त्विषाम्पतिः पादौ बृध्नस्तदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकस्वामिन् नारायणजगत्पते अयातयामतं कञ्चिद्वेदरूपं प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामाविवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्ना तुर्यलोकमवाप्नुयात्। जय जय श्री स्कन्दपुराणे गौरीखण्डे आदित्यकवचम्। ओं तत्सत् श्री सूर्यार्पणमस्तु। अथ श्री आदित्यकवचम्। ओं अस्य श्रीमद् आदित्यकवचस्तोत्रमहामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगति छन्दसि गृणीरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्रीसूर्यनारायणप्रीत्यर्थे जपे विनियोगः उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरैर्सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन्नाम यस्तुर्यकवचं सदा गृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ गृहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्तौष्वौ नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गलं पातु त्विषाम्पतिः पादौ बृध्नस्तदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकस्वामिन् नारायणजगत्पते अयातयामतं कञ्चिद्वेदरूपं प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामाविवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं
यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते। वेदार्थज्ञानसम्पन्नास्तुर्यलोकमवाप्नुयात्। जय जय श्री स्कंदपुराणे गौरीखण्डे आदित्यकवचम्। ओं तत्सत् श्री सूर्यार्पणमस्तु। अथ श्री आदित्यकवचम्। ओं अस्य श्रीमद् आदित्यकवचस्तोत्रमहामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगति छन्दसि गृणीरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकम् श्रीसूर्यनारायणप्रीत्यर्थे जपे विनियोगः। उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतम् देवासुरैर्सदा वन्द्यम् ग्रहैश्च परिवेष्टितम् ध्यायन् स्तुवन् पठन्नाम यस्तुर्यकवचम् सदा। गृणिः पातु शिरोदेशम् सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्तौष्वो नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गलं पातु त्विषाम्पतिः पादौ बृध्नस्तदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकस्वामिन् नारायण जगत्पते अयातयामतं कञ्चिद्वेदरूपं प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामाविवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नास्तुर्यलोकमवाप्नुयात्। जय जय श्री स्कंदपुराणे गौरीखण्डे आदित्यकवचम्। ओं तत्सत् श्री सूर्यार्पणमस्तु। अथ श्री आदित्यकवचम्। ओं अस्य श्रीमद् आदित्यकवचस्तोत्रमहामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगति छन्दसि गृणीरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्रीसूर्यनारायणप्रीत्यर्थे जपे विनियोगः। उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरैर्सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन्नाम यस्तुर्यकवचं सदा। गृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्तौष्वो नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गलं पातु त्विषाम्पतिः पादौ बृध्नस्तदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकस्वामिन्
नारायण जगत्पते अयातयामतं कञ्चिद्वेदरूपं प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामाविवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नास्तुर्यलोकमवाप्नुयात्। जय जय श्री स्कंदपुराणे गौरीखण्डे आदित्यकवचम्। ओं तत्सत् श्री सूर्यार्पणमस्तु। अथ श्री आदित्यकवचम्। ओं अस्य श्रीमद् आदित्यकवचस्तोत्रमहामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगति छन्दसि गृणीरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्रीसूर्यनारायणप्रीत्यर्थे जपे विनियोगः उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरैर्सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन्नाम यस्तुर्यकवचं सदा गृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्तौष्वौ नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गलं पातु त्विषां पतिः पादौ बृध्नस्तदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकस्वामिन् नारायण जगत्पते अयातयामतं कञ्चिद्वेदरूपं प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामाविवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नास्तुर्यलोकमवाप्नुयात्। जय जय श्री स्कंदपुराणे गौरीखण्डे आदित्यकवचम्। ओं तत्सत् श्री सूर्यार्पणमस्तु। अथ श्री आदित्यकवचम्। ओं अस्य श्रीमद् आदित्यकवचस्तोत्रमहामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगति छन्दसि गृणीरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्रीसूर्यनारायणप्रीत्यर्थे जपे विनियोगः उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या
वालखिल्यादिभिर्वृतं देवासुरैस्तदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन्नाम यस्तुर्यकवचं सदा गृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ गृहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्तौष्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गलं पातु त्विषाम्पतिः पादौ बृध्नस्तदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकस्वामिन् नारायणजगत्पते अयातयामतं कञ्चिद्वेदरूपं प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामाविवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नास्तुर्यलोकमवाप्नुयात्। जय जय श्री स्कन्दपुराणे गौरीखण्डे आदित्यकवचम्। ॐ तत्सत् श्री सूर्यार्पणमस्तु। अथ श्री आदित्यकवचम्। ॐ अस्य श्रीमद् आदित्यकवचस्तोत्रमहामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगति छन्दसि गृणीरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्रीसूर्यनारायणप्रीत्यर्थे जपे विनियोगः उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरैस्तदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन्नाम यस्तुर्यकवचं सदा गृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ गृहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्तौष्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गलं पातु त्विषाम्पतिः पादौ बृध्नस्तदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकस्वामिन् नारायणजगत्पते अयातयामतं कञ्चिद्वेदरूपं प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामाविवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं
तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नास्तुर्यलोकमवाप्नुयात्। जय जय श्री स्कन्दपुराणे गौरीखण्डे आदित्यकवचम्। ॐ तत्सत् श्री सूर्यार्पणमस्तु। अथ श्री आदित्यकवचम्। ॐ अस्य श्रीमद् आदित्यकवचस्तोत्रमहामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगति छन्दसि गृणीरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्रीसूर्यनारायणप्रीत्यर्थे जपे विनियोगः। उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरैर्सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन्नाम यस्तुर्यकवचं सदा। गृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्तौष्वौ नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु त्विषां पतिः पादौ बृध्नस्तदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकस्वामिन् नारायणजगत्पते अयातयामतं कञ्चिद्वेदरूपं प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामा विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नास्तुर्यलोकमवाप्नुयात्। जय जय श्री स्कन्दपुराणे गौरीखण्डे आदित्यकवचम्। ॐ तत्सत् श्री सूर्यार्पणमस्तु।